श्री गुरुभ्यो नमः हरिः ॐ अथ दुर्गा सूक्तम् ॐ जातवेदसे सुनवामसो मम राति यतो निदहाति वेदः स नः पर्षदति दुर्गानि विश्वा नावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टा दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारया नव्योऽस्मान् स्वस्तिभिरतिदुर्गानि विश्वा पोश्च पृथ्वी बहुला न उर्वी भवतो कायतनयाय शेयोः विश्वानि नो दुर्गः जातवेदस्सिन्धुं ननावा दुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यवितातनूना ऋतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमासधस्तात् स नः पर्षदति दुर्गानि विश्वा क्षामदेवो अतिदुरितात्यग्निः प्रत्नोषि कमीढ्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सी स्वाञ्चाग्ने तनुवं पिप्रयस्वा स्मभ्यं च सौभगमायजस्वा गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्र विष्णो रनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इह मादयन्ता ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ शान्तिः शान्तिः शान्तिः।